मम प्रणामम्। नीतिसारं जीवितसन्देशम् अत्र पठित्वा अहं विवरणं ददामि। विद्वानेव विजानाति। केवलं यः मनुष्यः विद्वान् भवति स विद्वान् एव विजानाति जानाति। विद्वज्जन परिश्रमं विद्वान् जनस्य परिश्रमं कर्म कुशलता केवलं विद्वान् एव विजानाति। न हि वन्द्या विजानाति। वन्द्या यः जन्मं ददातुम् अशक्यं भवति सा प्रसववेदना न जानाति। वन्द्या प्रसववेदना न जानाति। केवलं विद्वान् एव विद्वज्जन परिश्रमं जानाति। वन्द्या प्रसववेदना न जानाति। द्वितीयः सन्देशः माता पिता च मे शत्रुर्येण बाल्ये न पाठ्यते। बाल्यकाले माता पिता पुत्राय विद्या न ददाति चेत् यदि न ददाति चेत् माता शत्रु भवति पिता च शत्रु भवति। माता पिता शत्रु किं कारणात् भविष्यति? कारणम् अत्र वदति। पुत्र कुमारः पाठशालां नियोजयित्वा यः न पाठयितुम् अवसरं न ददाति सा माता शत्रु भवति पिता च शत्रु भवति। सभायाः मध्ये न शोभते सः अज्ञानी छात्रः विद्या विना सभा मध्ये न शोभति। हंस मध्ये बगा यदा हंस मध्ये बगा यदा न शोभते तदा अज्ञानी मूढः अविद्यावान् विद्वज्जनानां मध्ये न शोभते। तीसरः सन्देशः कर्पूर धूलि कलिता लवाले कस्तूरी काकल्पित दोहलश्री हिमाम्बुका भैरविशिच्यमानः प्राञ्जं गुणं मुञ्जति नोपलाण्डु। पलाण्डु ओनियन उल्ली। ओ पलाण्डु वृक्षः तद् फर्टिलैजर तद् वयं घातुं कर्पूरधूळि तदा कस्तूरी तदा हिमाम्बु सर्वं दत्वा पलाण्डु उत्पादनं करोति चेद् पलाण्डु तस्य गन्धं तस्य रुचि तत्र एव स्थापितं। रुचि गन्धं निवारणं कर्तुं किमपि कारणात् न साध्यं। कथमपि प्रवर्तनात् तस्य रुचि परिवर्तनं कर्तुं तस्य गन्ध परिवर्तनं कर्तुं न शक्यं। दुर्जनस्य स्वभाव परिवर्तनं बहु कष्टं भवति इति सन्देशः। दुर्जनस्य
मनःपरिवर्तनं, दुर्जनस्य स्वभावपरिवर्तनं, दुर्जनस्य वीक्षणपरिवर्तनं बहु क्लिष्टं बहु कष्टं भवति। आचार्यात् पादमादत्ते पादं शिष्यस्वमेधया पादं स ब्रह्मचारिभ्यः पादं कालक्रमेण च। वयं ज्ञानं विज्ञानं च विद्या अविद्या च स्वीकर्तुं पादम् एव आचार्यात् प्रतीक्षा करोति करिष्यति। अस्माकं जीवनार्थं ज्ञानं तदा विज्ञानम् अवश्यं भवति। तत् ज्ञानं तद् विज्ञानम् आचार्यात् पादमेव लभ्यते। पादं ज्ञानं विज्ञानं शिष्यः स्वमेधया परिश्रमं कर्तुं स्वीकरणं करोतुम् अवश्यं भवति। शिष्यः वयं सर्वे स्वपरिश्रमात् स्वयपरिश्रमात् पादं ज्ञानं विज्ञानं स्वीकर्तुं योग्यवान् स्वयं भवति चेत् वयं ज्ञानी च भवति भविष्यति भवान् शक्यम् इति ज्ञानयति। पादं स ब्रह्मचारिभ्यः पादं ज्ञानं विज्ञानं ब्रह्मचारिभ्यः बन्धुजनेभ्यः सुहृत्मित्रेभ्यः अपि स्वीकरणं करोतु। प्रथमः पादम् आचार्यात्, द्वितीयपादं स्वपरिश्रमात्, तृतीयपादं ज्ञानं विज्ञानं बन्धुमित्रात्, तदा ब्रह्मचारिभ्यात् सहपाठी तत्रापि तिस्रः पादः ज्ञानं विज्ञानं लभ्यते। पादं कालक्रमेण तु अन्तिमपादं केवलं कालक्रमेण वयं स्वीकरणं कर्तुं शक्यवान् भवति। तत्र प्रथमपादं गुरु ददाति, द्वितीयपादं स्वयं स्वीकरणं करोतु, तृतीयपादं तु ब्रह्मचारिभ्यात्, तदा चतुर्थपादं सम्पूर्णं ज्ञानं जीवित संसारे पुरोगमनं यः करोति सः अन्तिमपादं लभ्यवान् भवति। श्रुतम् इच्छन्ति पितरो, पितरः पुत्राय पुत्रेभ्यः च प्रसिद्धि कीर्ति इच्छन्ति। धनमिच्छन्ति मातरः, मातरः पुत्रेभ्यः धनमिच्छन्ति। पितरः कीर्तिमिच्छन्ति, पितरः कीर्तिमिच्छन्ति इच्छति, मातरः धनमिच्छति। बान्धवाः कुलमपि इच्छन्ति। बान्धवाः किमिच्छन्ति? बान्धवाः कुलं, प्रसिद्धि, तस्य बैक्ग्रौण्ड्, कुलम् इच्छन्ति बान्धवाः। रूपमिच्छन्ति कन्यका, कन्यका विवाहार्थं स्व वरस्य रूपमिच्छन्ति, सौन्दर्यमिच्छन्ति कन्यका। पितरः श्रुतं प्रसिद्धि कीर्ति इच्छन्ति, मातरः धनमिच्छन्ति, बान्धवाः कुलमिच्छन्ति, रूपम् इच्छन्ति कन्यका स्वविवाहार्थं कन्यका रूप सौन्दर्यवान् पुरुषः एव इच्छन्ति। मम प्रणामः, नमस्कारः।